महारुद्राय। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठ उमापतिं नमामि शिरसं देवो किमे मृत्यु करिष्यति। कालकण्ठं कालमृत्युं कालाग्निकालनाशनं नमामि शिरसं देवं किमे मृत्यु करिष्यति। नीलकण्ठं विरूपाख्यं निर्मलं निरुपद्रवं नमामि शिरसं देवं किमे मृत्यु करिष्यति। वामदेवं शिवं शान्तं लोकनाथं जगद्गुरु नमामि शिरसं देवो किमे मृत्यु करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थिति अन्तकारणं नमामि अनन्तं अव्यं शान्तं अक्षमाला धरं हरं नमामि शिरसं देव किमे मृत्यु करिष्यति। हरि ओम। शान्तिः शान्ति शान्तिः।